Okay. Perfect. All right. Okay, everyone. First of all, welcome. Happy Ganesha Chaturthi today. Today is a very, very auspicious day. Ganesh Chaturthi. It comes once in a year in Shukla Chaturthi in this particular month. And it is a very, very auspicious day for celebrating the energy of Lord Ganesha. Right? So, a lot of pujas happen, a lot of celebrations happen at your place. But I want to thank you for coming over to the Zoom and being part of this chanting celebration. We call it Mantra Snana, bathing in Vedic mantras on this day of some very sacred mantras, right? So before we go into what we're going to be doing today, let me do a quick introduction. My name is Aravind Venkatachalam and I reside in Austin, Texas. I am a volunteer with the Art of Living Foundation, founded by His Holiness Shri Shri Ravi Shankar Ji. We call him affectionately Gurudev or Guruji. And I've been with the foundation for almost 15 years now, and I've been teaching their programs for the last 10 years. And I've had this interest in Vedic chanting after I started doing my spiritual practices, meditation in general. So I learned many of the Vedic chantings that I chant on a daily basis. I learned it from Sri Krishna Anuvakurji from Cupertino, California. He was he was an amazing teacher who accepted to take me as a student and teach me a lot of the chants, including the Rudram, the great Sri Rudram. And during the COVID time, a lot of folks were gripped, many of us were gripped in the fear of what will happen next. Oh, it's COVID. What do I do? I should stay home. What will happen to my near and dear ones, right? So in that time, my Jyotish Guru, Pandit Sanjay Rath, he told me one thing, or he told our class one thing, that anyone who is studying Paravidya, meaning spiritual studies, and they are very diligent in it, it is very tough for Marana to come, meaning death to touch them. So that inspired me a lot, along with what Gurudev was asking a lot of people around the world to do, like to meditate, to go inward, use this time to better yourself, learn new skills. So I started an online Vedic chanting class, and during the COVID times in 2020, a lot of people learned chanting during that time from the Vedic scriptures from me, and it was a very big hit, and a lot of people loved doing that, learning new things, especially chanting. So we continued. So this is our 4th year with almost 5-6 batches completed. So we have taken a sankalpa, meaning we have taken an intention that what we have learned to chant for Lord Ganesha, we will chant it for the world. We will chant it for the public on particular occasions. And one of the occasion is on the birthday of Lord Ganesha, Ganesha Chaturthi. So I have a lot of my students who have learnt the chants from me to participate in this celebration online. And what we will be doing is to celebrate this energy of Lord Ganesha on this day. We will be chanting a very particular Vedic scripture from the Atharva Veda called Ganesha Atharva Sirsham. We will chant it a particular number of times, like a japa. It is a long text. It takes at least 5 minutes to chant the complete thing. So all my students, including me, will present our chanting of this
great Ganesha Atharva Shirsham for 21 times as a japa to all the people who are here, right? So before I go into explaining what is Ganesha Atharva Shirsham and what is the benefits of chanting Ganesha Atharva Shirsham, I wanted to touch upon what can you be doing while we are chanting, right? That is more important, right? So while we are presenting these chants to you, you are welcome to chant along with us if you already have learnt the text. If you know how to chant the Ganesha Atharva Shirsham, you're welcome to chant along with us, but on mute, right? We will have only one of the persons, the chanter alone, unmute and present their chanting for us, and we will stay unmute completely towards the end of this program, right? So I will be hosting this along with a few of my other students. We will take turns in chanting the Ganesha Atharva Shirsham multiple times. Now, as you're listening, if you know the chant, you can join along with us. You can just Google Ganesha Atharva Shirsham text and you will be able to get the text in English or whatever your local language or your mother tongue is that you're comfortable with. So you can follow along with us. You can follow along with us, right? It's good to do that. This is a good day to start learning something about Lord Ganesha. Yeah. If you do not have an experience in Vedic chanting, you are welcome to just sit quietly with your eyes closed and meditate for the chant. It is more auspicious to actually listen and meditate when you are listening to this chants, right? So you're welcome to sit and meditate along with all the people here while you listen to this chant. You're more welcome to do that too, right? So these are your two options: to chant along, to watch and chant along, as well as you can meditate. These are your two options. Now, when what is the benefit of doing this? When a very powerful chant like the Ganesha Atharva Shirsham is chanted even once, it has got immense effect on our physical body, on our subtle body, at the mind level. When I say subtle, it's at the mind level, and also at your spiritual body. That is the power of these Vedic chants. To listen to them, to understand them, to know the meaning of them gives immense power at a very subtle level. Now, in order to enhance the effect of this, what the rishis have said is, you do it multiple times, and they called it japa. Japa, right? Japa, meaning you do it multiple times consecutively, again and again, for a particular number of times. Usually it is 108. Right? 108. There are 12 rashis, 12 houses, zodiac houses, 9 planets. So there are 12 into 9 combinations, which is 108. Right? If you can't do 108, then you do 54. If you can't do 54, then 21. If not 21, at least 11. Or minimum 3 times. Right? If you want to do roundings, if you want to do multiple rounds. So taking a huge, beautiful text like Ganesha Atharva Shirsham and then doing japa on it does not happen frequently, because it takes quite some time to chant, to complete that many rounds, right? And also a lot of energy. It's not easy to sit and a single person chant it again and again and again for multiple times. So that is the reason why I've asked all my students to come and join. And you can see they've all like switched on the cameras, beautifully decorated, ready to chant and meditate along with us, showing off their Ganeshas. You know, if you look at each of these pictures, you will see that they are showing their Ganesha idol or a picture that they have been praying to as they've been learning the chants, right? So we will take turns in chanting all of this. Now, what is this text? Why is this so powerful? What are the benefits of doing this? So Ganesha Atharva Shirsham. Ganesha is the name of Lord Ganesha. So we will go into what does Ganesha signify
in a bit, because rather than me explaining that, I would rather have someone else explain to us, and we would probably love hearing to that person too, right? So, Ganesha, Atharva. Tarvana means to shiver, shake. Atharvana means to be stable, steady, not shaky. Sirsham means the head. This is one of the meanings. There are multiple meanings that people have given for this text. So when you chant the Ganesha Atharvana Sirsham, you are stable like Lord Ganesha. Your head is stable, meaning your thoughts, your thinking, your process, your thought patterns are not shaky, meaning you're not very flaky and fleeting. You're focused, you're steady, your one pointedness is high when you chant a text like this. So, Rishi Atharva or Atharvana, who is the author, father of Atharvana Veda, has said a few of the benefits for chanting Ganesha Atharva Sirsham. And it goes into a long text. It's called the Phala Shruti, meaning the benefits of the fruits that you can gain by studying and meditating on Lord Ganesha by chanting this particular text. That's called Phala Shruti. The fruits of listening and meditating and contemplating on this text. So it goes into a lot of things, saying Etada Tirvasirsham Yodhite, like you will become one with the Brahman, meaning you will attain the ultimate consciousness. You will be able to become a master of all knowledge. You will be able to become or attain the four main goals of a human being who has taken birth on this earth, Bhuloka, which is Dharma, Artha, Kama, Moksha. These are called the four Purusharthas, the four main goals for a human being. Dharma, righteousness. Artha, wealth, means, resources. Kama, all your desires. And Moksha, ultimate liberation. These are the four main goals for anyone who is born on this earth. You will be able to attain these goals when you pray to Lord Ganesha using this text. And a lot of things have been given. If you fast, for example, it is said if you fast on the Chaturthi, mainly this Ganesha Chaturthi, and pray to Lord Ganesha by chanting this text, you become a master of all knowledge that you seek. Right? We want knowledge, right? For anything that we have to do, we need to have the knowledge of how to do it. After that, you need the skill to do it. The third thing is you need the resources even if you have the skill to do it. And the fourth thing is you want a smooth beginning, middle and end. No obstacles, nothing deviating you, nothing pushing you away. Correct? You need these four things to achieve anything in life. Whether you want to achieve a promotion, whether you want to learn a particular text, whether you want to do something outside of your life. Right? All of these four things are required. And Lord Ganesha is the master of all these four things. He is the one who gives us knowledge. He is the one who gives us the resources. He is the one who gives us the skill. And he is the Lord of obstacle himself. If he wishes, he can put an obstacle. And if you pray to him and if you please him, he removes the obstacle. So for us to attain a particular objective in our life, Lord Ganesha is the primordial energy that we have to get the blessings from. So that is the reason the ancient seers, the rishis have said, anything that you start in life, you start by paying your obeisance to Lord Ganesha. Pray to Lord Ganesha first. Because he is the Lord of all obstacles. Only when Lord Ganesha gives permission does all the other energy and subtle energies come together to give you success and give you
that hope and give you the skill and resources and limitless energy. It's only if Lord Ganesha wishes. So obtaining his blessings is of utmost importance on anything that we start, whether it is a material pursuit or whether it's a spiritual pursuit. Anything, he is the forefront of what. So you would have noticed whenever you had done any puja at your home, or you go to the temple, or if any homa or yajna is happening, you will notice the priest first pray to Lord Ganesha. Right? Have you all noticed praying to Lord Ganesha as first? You will see they either have a Ganesha idol or they make a Ganesha by taking turmeric and keeping it like a small triangular shaped trikon on a betel leaf, and they say that is Lord Ganesha. Haridra Ganesha, he's named Haridra Ganesha, yellow Ganesha, turmeric Ganesha. So he is always prayed to first for an obstacle free beautiful journey and to obtain what was our objective. He is the ultimate divine energy in that forefront. So today we will be praying to Lord Ganesha. It's a very good day to pray to Lord Ganesha, right? So we will be presenting the Ganesha Atharvasirsham. I was talking about the benefits. I wanted to touch upon one very particular benefit that a lot of people don't know. So one of the things that is said in this is, when you pray to Lord Ganesha, there are 5 great sins that are washed away or you're freed of. It's called Pancha Mahapapat. Pancha Mahapapa, meaning 5 Maha great Papat sins, or not so great things that we have done. So he is freed from the great 5 sins that he might have committed either in this lifetime or in your previous lifetimes. So I wanted to talk a little bit about that, to give you something that you probably did not know. What are these 5 great sins? It is said the first one of this great sin is called Brahmahatya. Brahmahatya means killing of a Brahmana, a teacher, someone who has given their life to spread the knowledge for mankind. So that particular person is called a Brahmana. So when we take the life, when a Brahmana is killed, all the different opportunities of students who could have learned something from that particular teacher have lost that opportunity in this lifetime. So when a Brahmin is killed, it is considered a great sin, because the knowledge that person had done any sadhana on or obtained by the grace of the divinities is lost forever. Meaning it's lost for that particular period of time until someone else will come and do the same sadhana to obtain that knowledge again, and then that person needs to spread it. It takes time. So many people have lost the opportunity to learn from a great scholar. So Brahmahatya is one of a great Mahapapa. The second one is Surapanam. It is, what do you say? See, this is given in the Shastras, so it's not, a personal opinion. Surapanam means drinking intoxicants. So alcohol, a lot of intoxicant that take over your mind. It is considered as a papa. Why? Because you lose your awareness of consciousness, and because of that you tend to do mistakes. We all tend to do mistakes when we are caught up in these things. So Surapanam is considered one of our sin. Third one is Steyam. Steyam means wanting something from other people and taking it by whatever means. So thievery, stealing something from. So in Yamas and Niyamas of Patanjali Yoga Sutras, we have come across this word called Asteya, meaning non-stealing is one of a virtue that we'll have to
cultivate in order to progress spiritually, right? So steya is that root. Steya means stealing something, taking by force, taking without the other people's consent. That is considered as one of a big sin. The fourth one is again related to Guru. Guru Jnanagamaha, meaning doing, literal meaning means doing adultery to the Guru, to your teachers. I would say it's not listening to them and then doing not so great things to the teacher who has given you this opportunity on this knowledge in this lifetime. That is a big sin. And the fifth one is very interesting. Being in Sangha with any of the previous above four sinners. Right? That is also a sin, because you get affected by the people that are around you, your Sangha. Right? If your Sangha is predominantly people like this, you are eventually going to become like that too. It's going to have a prabhav on you. It is going to affect you in some ways. Right? So having these above four sinners as part of a close friend circle, or that you work, like, whatever, not work with, but having them as your buddies is also a sin. Now, these sins could have been happened without our awareness, or it could be happened with awareness. But how do we get freed from these 5 great sins? Ganesha Atharva Sirsham. By learning Ganesha Atharva Sirsham, chanting and meditating upon it. That is the solution out. Interesting, no? Have you heard this before? Panchamaha Papas for human beings? So it is there in the Falashruti section of Ganesha Atharva Sirsham. Right? So after we do 21 times of Ganesha Atharva Sirsham Mantra Snana, I also tend to, it's always good to meditate following the chant. So we will do a short meditation after it. Right? I will play a short video of a meditation by Gurudev, Sri Sri Ravi Shankar. You can all meditate along with him. And very, very coincidentally, it is a meditation on Ganesha Atharva Sirsham that Gurudev has done. So we will meditate from using Gurudev's voice upon Ganesha Atharva Sirsham itself. And after that, or before the meditations, we will do a mantra japa. Mantra japa is energized words put together to form a phrase or a sentence which helps you to win over your mind. Mantra. So Ganesha Atharva Sirsham is a collection of mantras. Right? We will do a particular mantra japa today, and this mantra is for Lord Ganesha. And I will keep what this mantra does to us as a secret. So if you stay along with us and do it along, if you stay with us until the end, you get to also do the mantra japa along with me. So I will do it 108 times and I will show you how to do it. You're all welcome to join and chant along with me in mute wherever you are. So we will learn a particular mantra japa. And then we will, you can stay along and have, we can do some chit chat, question and answer sessions. And I have a few people who have agreed to co-host along with me. So you can put your questions in the chat and they will be able to answer. Right? Now, coming to the main hero of today's evening. Who is Lord Ganesha? What is he? I've heard a lot of stories from my parents and teachers and all that. Is it really true? Did they cut off his head and put in an elephant's head? What does it signify? What is this energy? Why is he easily the most popular Hindu Vedic gods in the whole world, not just in India or in Asia? They have found prayers and pujas and vidhis, meaning people who followed Lord Ganesha in the Andes mountain. Incas followed them, and they have gone and unearthed Lord Ganesha statues in South America, in Europe, which dated to like thousands of years back.
So very easily he is the most popular Sanatana god. Why? Why? What does he represent? How is he so popular across all culture and religion? To say what he is about, I'm going to be playing a small video, and let's see who's going to be coming for us to answer this question. Let me see. Share screen. Share sound. In life, you need to have these three things: music, logic, and meditation. So these symbols they're timeless. Meanings for the words change, but the symbols are eternal, universal. And that's how ancient people spoke more in symbols. Same way we see Ganesha, you'll see Ganesha has a big tummy, and in the tummy there is a serpent. The serpent indicates awareness. Big tummy means acceptance, and the serpent indicates with mindfulness, with awareness. You can accept things unconsciously too, but when you accept with awareness, it makes a whole lot of a difference. And in the two hands of Ganesh, there is a rope in one hand, and then the Ankush, a sphere which wakes you up and which binds you. Knowledge is binding. It binds you to the truth, to the life, to all that is benevolent. And then in one hand, Ganesha does not keep books. He keeps sweets, modak, laddu in the hand, and is blessing you, laddu. Yeah, enjoy. Knowledge should bring bliss inside. The true knowledge makes you light, and it's not something so heavy. You hear sometimes knowledge and you feel so heavy and bogged down. No, knowledge should be freeing, and it's exuberating, exhilarating your whole consciousness. With knowledge, we should feel blissed out. That's what the modak indicates. Modak is, there's no obstacles in life. Everything in life is taken, is accepted as a part of life, and you keep moving forward, not stuck in the past, not worry about the future, but celebrate every moment, taking life in its totality. That is wisdom, that is knowledge. The power of knowledge alone can make you do this. Only knowledge can keep the bliss and joy in you alive. If someone is miserable, has a drooping face, that means they are not utilizing their knowledge power. If you have knowledge, there is no way you can get depressed. No way. Impossible. Today the world is depressed, it's because they lack this wisdom, they lack this knowledge. Hey man, wake up and see. Man and woman both. Wake up and see. Everything is changing. This awareness, everything is changing. This knowledge, everything is changing. And you cannot hold on to anything. And nothing is worth holding on to. Everything is going. And you realize there is something, that something which we don't want to name, that something is always there with you. Unblemished, untainted spirit, ever shining, eternal, is what you are. For this you don't have to acquire information. You simply have to learn to see these two sides. One is confirmed awareness, another is I don't know awareness, the innocent,
blossoming of consciousness. Okay. So that was Gurudev giving you a glimpse into the hidden meanings and symbology of Lord Ganesha. There are multiple videos where he goes in detail. So I would love to all of you to go and search for it and, read out what he has said. He has given some amazing knowledge on who Lord Ganesha is. So now, I think we have been talking a lot. I think we should get to chanting now. Are you all ready? Shall we go into chanting the Ganesha Atharva? Yeah. I would love to see all of you. So if you can turn on your cameras, and if you are in a decent spot and you are ready and you can turn on your cameras, I would love to have you turn on your cameras. Okay. All right. So all my students, so you all know how we do the chanting. I will do the Shanti mantra. You don't have to do Shanti mantra. You always start from Namaste Ganapate. So I do the Shanti mantra. I chant until Falashruti. Right? I don't say I can probably, if you want to say Om Shanti, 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 that's fine. After that, I call upon the next person to chant. You unmute and you start from Om Namaste Ganapate until the Falashruti. Right? And then I or someone else will call your name, and we will keep doing this for every round of Ganesha Atharva that we chant. If you have flowers next to you, we offer it to a particular form of Ganesha by saying Om, name of the form, Namaha. So I have a few flowers. I'll be saying Om, the name of that form of Lord Ganesha, and give. So there is a particular 21 names of Lord Ganesha. Right? That's so we will be using that, the names, to chant for Lord Ganesha. And after every round, we will just offer a flower to him. Okay, if you don't have to worry about the names, I will be chanting the names. You just keep chanting the Ganesha Atharva. Okay, all right. And the last round, the 21st round, I will again chant the Ganesha Atharva. I will chant the Falashruti then. So we chant the Falashruti only at the 21st time, and then we all end with Shanti mantra after 21 rounds. You all got it? You all remember, right? We have done this multiple times in the solar eclipse chanting and previous years Ganesha. So we follow the same methodology. Yeah. Now, if you, all my chanting students, if you have not given your name yet and you want to chant, please send a private message to a person called Kirti. He is collecting the names. He is maintaining the order in which that we will chant, or the list of names. If we not have 21, then I will chant again multiple rounds in between, or I'll ask someone else to chant. But if we have 21 names, then you all will have unique chanters. Yeah. So please let Kirti know. Keerthi. Kirti is here, right? Where is Kirti? He's here. Yeah, there he is. Okay. We'll get started. Now, before I start my chanting, I usually do a quick prayer to the Guru and Ganesha himself with some different chant mantras, and to the source of this knowledge for thanking us, to bringing us all together at this time, and to also help us meditate and for the flow of the knowledge, right? So if you all know the mantra, you can all chant along with me. Otherwise, let's keep our eyes closed. And if you want to, you can keep it in the Namaste Mudra for to pay your obeisance to the divinity. Om Gurur Brahma Gurur Vishnur Gurur Devo Maheshwarah Guru Sakshat Param Brahma
Tasmai Shri Gurave Namah. Om Gam Ganapataye Namah. Om Glaum Ganeshaya Namah. Om Shrim Hrim Klim Glaum Gam Ganapataye Varavarada Sarvajanam Vashamanaya Swaha. Om Shri Mahaganapataye Namah. ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः. Jai Gurudev. So, just a quick reminder to all the students who are planning to chant. Remember the 5 things that we all see for a chant. Balam, Sama, Swara. You remember, right? So keep that in mind. Pace. We want to chant at a particular pace. And remember the energy. Yeah, you all know what I'm talking about. Om Bhatram Karne Vishrunuyaama Devaah Bhatram Pashye Makshabhiryachatraah Sthirairangai Stuštuvagum Sastanubihi Vyashema Devahitam Yadayuh Swasti na Indro Vrittashravaah Swasti nः Pusha Vishvavedaः Swasti nastarkshyo Arishtanemihi Swasti no Brihaspatirdhadatu. Om Shanti Shanti Shanti. Om Namaste Ganapataye Tvameva Pratyakshan Tatvamasi Tvameva Kevalam Kartasi Tvameva Kevalam Dhartasi Tvameva Kevalam Hartasi Tvameva Sarvam Khalvidam Brahmasi Tvam Sakshadatmasi Nityam Ritham Vachmi Satyam Vachmi Avatvam Mam Avavaktaram Avashrotaram Avadataram Avadhataram Avanuchanam Avasishyam Avapaschattat Avapurasthat Avottarattat Avadakshinattat Avachortvattat Avadarattat Sarvato mam pahi pahi samantat Tvam vangmayastvam chinmayah Tvam anandamayastvam brahmamayah Tvam satchidananda dvitiyosi Tvam pratyaksham brahmasi Tvam jnanamayo vijnanamayosi Sarvam jagadidam tvatto jayate Sarvam jagadidam tvattasthishthate Sarvam jagadidam tvayi layameshyate Sarvam jagadidam tvayi pratyete Tvam bhumirapo nalo nilo nabah Tvam chatvari vakpadani Tvam gunatrayatitah Tvam avastathrayatitah Tvam dehatrayatitah Tvam kalatrayatitah Tvam mooladharastitosi nityam Tvam shaktitrayatmakah Tvain yogino dhyayanti nityam
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याधौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमुक्तये नमः एतदतिर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापन्न शयति प्रातरदीयानो रात्रिकृतं पापन्न शयति सायं प्रातः प्रयुञ्जानो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्धास्यति स पापीयान् भवति सहस्रावर्तनाद्यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति इत्यतर्वणवाक्यम् ब्रह्माद्यावरणं विद्यान् पिबेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत् ॐ शान्तिः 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 ॐ सुमुखाय नमः Rajiv, you can chant. ॐ
भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचान्मवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरं गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं सगंहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। ॐ घनाधीशाय नमः। Sam, you can chant. ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुं सस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः
स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मात् त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तुर रूपं नादसन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ उमापुत्राय नमः चैतन्य ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः
स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपं नादः सन्धानं सगंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः ॐ
Gajamukhaaya Namaha. Kirti, you can chant. Chaitanya, can you spotlight? Okay, I'll do. ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितैन्यदायुः स्वस्ति न इन्द्रो रुद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वाय्योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण हृद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः
नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ लम्बोदराय नमः। So, guys, before we continue this, I just wanted to actually welcome Shastri ji to this Zoom. Shastri ji, is very, very nice to see you. Shastri Venkatachalam ji. He is one of the first teachers who actually initiated and taught me mantra sadhana. It was back in 2010 and 11 in Santa Clara. So it is very nice to have him here. Shastri ji, namaskaram, Jai Gurudev. You are on mute. If you can unmute and actually say a few words to bless us, it will be very nice. Boy, it's a very, very surprise, pleasant news to me that you are doing this. It is all your blessings, Shastri ji, your blessings. No, no, this is your effort. I only show the way, but you walk the way. And I'm very pleased to see that you are all focused very much and you are chanting Adharva Sirsha, everyone, and may the grace of the divine in the shape of Guru, Ganapati bless us all and give us good thoughts, good health, and good life. Thank you so much, Shastri ji. Thank you so much for your blessings. Rajiv, thank you. All right. Okay, let us continue. Yes, Yes. they can listen. They cannot chant. Probably they will be tired to chanting. Huh? So anybody can listen these chants. Yes, yes, yes. Somebody was raising the question whether pregnant women can listen to this. I say very much so. You can listen. Can listen, That- correct. Yes, that will give good vibrations to the child inside, so that they will have very good future. Absolutely. Absolutely. Thank you so much, Shastri ji. Thank you. You are welcome. All right. એક Abhigna, વસ્તુ તું કરે એટલે બધું બધાને ખબર પડી જાય. જે અહીંયા કાર્ડ સ્વાઇપ કરે, જે અહીંયા એ હોય, બધે બધું ખબર પડે. if we all can mute, that will be great. Thank you. Abhigna, you can chant. ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि
त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आपदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। ॐ हरसूनवे नमः। Amit Bhatt, you want to chant? ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्
सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचिद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः ॐ शूर्पकर्णाय नमः। शिवा शिवा समुद्रला। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि त्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः
त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् घनादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेश विद्या धनक ऋषिः निःसृत्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं प्रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः ॐ वक्रतुण्डाय नमः. Ashwani, you can chant. ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं प्रीतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात्
अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रतीयते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टियादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः ॐ गुहक्रजाय नमः। चेतना मंजुनाथ। Chetana, are you there? Yeah, You can can chant. hear me? Yeah. ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात्
अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा आक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायि योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकर्षिः निःसृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमः ॐ शान्तिः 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 ॐ एकदन्ताय नमः। मेधा जोशी। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात्
अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं क्षत्रित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरों गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः ॐ हेरम्बाय नमः। भावना। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागं सस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि
त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्ततिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणपतिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुष्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तेर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। ॐ चतुर्होत्रै नमः। Shalini Kurumatur. You can start from Om Namaste Ganapati. You don't have to chant the Shanti mantra in the start. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात्
अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं त्वत्तो जायते सर्वं जगदं त्वत्तः सृष्टति सर्वं जगदं त्वयि लयमेष्यति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्राह्मण भूर्भुवस्रोम् गणादिं पूर्वमुच्चार्य वर्णादीं सदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण दत्तम् एतत्त्वमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगंहिता सन्धिः सैषा गणेशविद्या गणकर्षे निश्चित्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनापरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसाय श्रीवरदमूर्तये नमो नमः ॐ शान्तिः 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 ॐ सर्वेश्वराय नमः. Rajalakshmi. You can chant. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोतरात्तात् अवदक्षिणात्तात् अवचोर्ध्वार्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण धृतं
एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकतन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ शान्ति शान्ति शान्तिः ॐ विकटाय नमः. Mausami Desa, you can chant. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता
ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। ॐ हेमतुण्डाय नमः। ராஜா மாமா நீங்க பாருங்க. From Om Namaste Ganapati Anga. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सद्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयत्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सद्वं जगतिदं त्वत्तो जायते सद्वं जगदिदं त्वत्तस्तिष्ठति सद्वं जगदिदं त्वयि लयमेष्यति सद्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरूं गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च अन्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं सगंहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निसृद्गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्
आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्थलम्बोदरैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्ति शान्ति शान्तिः ॐ विनायकाय नमः। अनिमेष। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खड्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धे एन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ शान्ति शान्ति शान्तिः ॐ कपिलाय नमः। Sampath, so last few rounds of power chanting, huh? ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि
त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं रतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं भिन्दुरुत्तररूपं नाथः सन्धानं सगुंहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्भोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्तिः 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 ॐ वटवे नमः ललिता टाटा ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति
त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरों गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ शान्तिः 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 ॐ भालचन्द्राय नमः यमुना ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात्तात् अवचोर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः पञ्चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः
अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगुंहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः नृचिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय ये नमः ॐ शान्ति शान्ति शान्तिः ॐ सुराग्रजाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृत्तश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्त्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम्
बिन्दुरुत्तररूपं नादस्सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निसृत्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतदतिर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमदीयानो दिवसकृतं पापन्नाशयति प्रातरदीयानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद्धास्यति स पापीयान् भवति सहस्रावर्तनाद्यङ्गं काममदीते तन्तमनेन साधयेत् अनेन गणपतिर्मभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नन् झपति स विद्यावान् भवति इत्यथर्वणवाक्यम् ब्रह्माद्यावरणं विद्यान् पिबेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलम् अवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं भेद इत्युपनिषत् ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृत्तश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः ॐ ॐ सिद्धिविनायकाय नमः। So we have completed 21 rounds of Ganesha Tarvasirsham successfully. So now what we will do is we will do a japa of a mantra. This is a very, very special mantra, very powerful mantra that we are going to do a japa of.
A mantra that will help all of us achieve our objectives. And this mantra is given in the Shiva Purana. It is said that Ganesha has got two Shaktis, two wives, Siddhi Devi and Buddhi Devi. Siddhi Devi is the one who gives all the abilities and the accomplishments. Siddhi means skill, perfection. So when Siddhi Devi's blessings is there, you have the ability and you can accomplish whatever you set your mind to. When Buddhi Devi blesses us, it gives us supreme intelligence and sharp mind. Now, with these two Devis, there are two children that is supposed to be for Ganesha. So they have two children each. The first children is Lakshya, attainment of goal, which comes from Siddhi Devi. So when you have the abilities, and what you can do is with those abilities and Siddhis, you are able to accomplish anything. That is your Lakshya. The other child name is Labha, gains, hopes, your desires, whatever you are gaining, that you have put an intention and taken a sankalpa for, that's called Labha. And that comes from Buddhi Devi. So if you want to gain in life, if you want to have that hope, you have to ask for intelligence, Buddhi. When you are very smart, you attain whatever you set your mind for. So both these objectives, Lakshya and Labha, if you all know a little bit of Jyotish, it will help. So even if you don't know, don't worry. It is just to people who know Jyotish, they will appreciate it. So I have to give a Jyotish reference to what I'm saying. Lakshya and Labha are in the 10th and the 11th Rashi of the Kala Purusha. 10th, you all remember, is the house of karma. When your karma is right, when you put your karma towards the right direction, then you attain gain, which is the 11th house of the 11th Rashi of the Kala Purusha. Now, if you remember the Kala Purusha Kundali, the chakra, what is the 10th and the 11th Rashi? You will see it is Capricorn and Aquarius, Makara and Kumbha. And who rules these two Rashis for the Kala Purusha? Which these Rashis? It is Shani Maharaj, Shani Bhagavan. So it is not easy. Shani will make you work hard in order to go after, to have the right karma and to give you the fruits of the karma. That is why in this world, even though people put efforts, they don't get gain. Or some people don't even know where to put efforts because the buddhi is not there. If buddhi is there, siddhi is not there. If the siddhi is there, they don't know where to put it for the right gain. So you need to have both of these, buddhi and siddhi. And who is the Lord or the Pati for both of these Devis? Ganesha. So when the Ganesha's blessing is there completely, you get buddhi and he will give you siddhi. And when these two are there, there is a secret third Shakti to him that is called riddhi, vriddhi. Generosity, more will come to you. But Ganesha will not come and his blessings will not be fulfilled unless we have another di, that is Shuddhi. So you need to have Shuddhi first as a prerequisite for Ganesha to come and sit in your life. Once Ganesha's blessings is there completely, he will give two things, Buddhi and Siddhi. With both of these, you get Vriddhi. Growth. Right? So, Shuddhi is up to us. How pure we are, what intentions we hold in our mind, what kind of character we are, it is up to us. So, we cannot do much. But now, I'm going to be doing a japa of a mantra which will help us get Lakshya and Labha. Vriddhi will automatically when all the three are there. Right? So, before we go into taking and doing this mantra japa, please bring to your conscious memory
of something that you have been wanting to achieve for quite some time. For some of you, it can be a relationship, getting married, or it could be a kid, or it could be a job. It could be anything, you know. But the funny thing is, it cannot be moksha alone, because moksha is not in the 11th house, it is in the next house. So very purposefully kept it in a different house. You cannot, Shani Maharaj doesn't give moksha, he only gives you karma and labha. So other than moksha, which we all anyway have because we have Gurudev in our life. So something that you want materially or spiritual that you have been waiting to achieve, just bring that to your conscious memory, and then we will do a mantra now. And I will be doing it in the mantra, and you can all follow me. Especially people, since this is directly dealing with the house Rashis of Shani Maharaj, anyone in Sade Sati, Shani's Prabhav is too much. Shani is troubling all of us too much nowadays, because he is in retrograde motion currently in the sky, meaning Vakri. So he is making us work extra hard to achieve even the basic things. Isn't that? Have you all not felt the energy of Shani Maharaj lately? So he is going to be like that until the end of November. So Sadi Sati, anyone that you want and all of that, they can also come and sit to listen to this mantra. Yeah. So I will do the mantra. You all can follow me if you can. The only thing is, as a cautionary, I will say is, it is a pretty little longer mantra. So it might energize you too much if you do it at the pace along with me. And I know it is already too late at the EST and beyond folks. PST folks can do. It's only 7 p.m. for them, and CST it is 9. So EST folks who are still here, it's probably too late for you to do a japa. So I would say just listen to it and meditate if you can. Bring the sankalpa to your mind and and what is the beauty or the secret of sankalpa? You take it, you bring it to your conscious memory, give it the Shakti, surrender. The surrendering part needs to also be there for the sankalpa to fructify. So surrender it to Gurudev, surrender it to Ganesh, and let it go. Telling that I want this according to my buddhi, this is what I want. So please give this or better. So add that tail, like Ganesha's rat, mouse. He's got a tail, Mushika. So add that beautiful tail saying that I think I want a better job, or I want a job right now, or better, whatever you think is better for me. So add that tail, that or better. So let's do the japa now. So folks who wants to do the japa, we have a japa mala, Rudraksha mala that we do. We will do 108 times. And the mantra is, let me share my screen for the mantra. You all can see, right? Yeah, this is the mantra. It is called Labha Siddhi Mantra. Labha Siddhi Mantra from the Shiva Purana. So very, very powerful. Even Shiva had to pray to Lord Ganesha in order to go and win the war when he wanted to destroy the 3 cities. Tripura, right? He wasn't able to achieve it in the one go. He had to first pray to Ganesha and then will he go. So how does this mantra go? Om Laksha Labha Yutaya Siddhi Buddhi Sahitaya Ganapataye Namah. Om Laksha Labha Yutaya Siddhi Buddhi Sahitaya Ganapataye Namah. Om Laksha Labha Yutaya Siddhi Buddhi Sahitaya Ganapataye Namah. This is what we are going to be doing 108 times. I will go at a decent pace, and you will see my pace varies as I go. I'll start slow so that you can all follow, and then I'll increase, and then at the last it will be at rapid pace coming towards the end, right? So let's get started. For people who don't want to chant, meditate. Keep your eyes closed, spine erect, comfortably sit, close your eyes, bring the sankalpa to your memory, surrender it, and listen to the mantra.
ॐ लक्ष्यलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। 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 ॐ लक्ष्यलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः।
ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। ओम लक्षलाभयुताय सिद्धिबुद्धिसहिताय गणपतये नमः। Just sit with your eyes closed. We'll do a meditation by Gurudev. This meditation is Ganesha Atharva Shirsham. It is in Hindi. Even if you don't understand, just soak in the divine vibration. सीधा बैठ जाओ, आंखें बंद करो। मुस्कुराते रहो। अब गणपति सर्वशीर्ष में बैठते। गणपति हमारे पीछे हैं और हमारे सामने हैं, हमारे दाहिने बाजू हैं और बाएं बाजू हैं, हमारे ऊपर है और नीचे भी है और हमारे भीतर है और हमारे मूलाधार में हमेशा बैठे हुए हैं और हमको चारों ओर से संरक्षण कर रहे हैं, सभी तरह से हमारी रक्षा कर रहे हैं। और ये वायु के रूप में गणपति जी है। गहरी सांस लीजिए। भीतर बाहर वायु जो है वो गणपति ही है। अग्नि भी गणपति जी है और सूर्य भी गणपति है, चंद्रमा भी गणपति है, शिव भी गणेश जी हैं, देवी भी गणपति है, विष्णु
ब्रह्मा, सभी देवताओं के रूप में गणपति ही हैं। और हमारे रक्त में वो ये गणपति ही रक्त के रूप में है। लाल रंग जहां भी दिखता वो सब गणपति है, उन्हीं की वजह से लाल रंग है। आकाश भी गणपति है, पृथ्वी, जल, वायु, आकाश भी गणपति है। आपकी खुद की आत्मा गणपति है। हमारी अपनी आत्मा गणपति ही है। साक्षात आत्मा गणपति है। हमें सब देने वाले गणपति हैं। धातार धारण करने वाली, इस पृथ्वी में सारे जीव जंतु को धारण करने वाली शक्ति ही गणपति है। यहाँ सब कुछ मिट जाए, कुछ बच जाता है, वो भी गणपति ही। नित्य शाश्वत कण कण में जो व्याप्त चेतना है वही गणपति है। और तुम भी गणपति ही हो। ये मैं हूँ, ये भी गणपति है। योगियों के हृदय में हमेशा जो होते हैं वही गणपति। योगियों में जागृत होते हैं, औरों में सोए हुए होते हैं। मूलाधार में सब में स्थित है, योगियों में वो जागृत हैं। अपने मूलाधार चक्र पर ध्यान ले जाएं। लंबोदर एकदंत गणपति हमारे भीतर हैं। सब बाधाओं को निवारण करके आनंद रूप आनंद प्रदान करते हैं। वे जागृत हो, हमारी रक्षा करे और हमको आनंद प्रदान करे।
और सब वर देते हमें। और सब कुछ स्वाहा करके स्वाहाकार करते, समर्पण करते। मन, बुद्धि, चित्त, अहंकार, इच्छा, भय सबको समर्पण कर दे। स्वाहा करके विश्राम। और धीरे धीरे आंखें खोल सकते हो। So Gurudev was saying that Ganesha is everywhere. In front of us, behind us, to the side, upwards. He is in every form that you see that is manifested. He is the creator, he is the sustainer, he is the destroyer. All the divinities that we see, it is nothing but Ganesha. And finally he says, Ganesha is your very soul. Your Atma is nothing but Ganesha. So Ganesha is everything. It was a good, nice meditation, right? With Gurudev. Okay. So that brings us to the end of this program. We started off with some knowledge. Then we did 21 times, 21 rounds of Ganesha Atharva Sirsham. The students of my Vedic chanting class presented that. We did a japa of the Labha Siddhi mantra from Shiva Purana. And we did a nice short meditation with Gurudev on Ganesha Atharva Sirsham himself. I hope you all enjoyed it. And again, happy Ganesh Chaturthi to all of you.